शत्रु विध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रु विध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविधि। विध्वंसि स्तोत्र सम्पूर्णम्। शत्रु विध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रु विध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रु विध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रु विध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात्। कार्यसिद्धि न संशयः। इति श्री शत्रुविधिवंसि स्तोत्र सम्पूर्णम्। शत्रुविधिवंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविधिवश्यस्तोत्र सम्पूर्णम्। शत्रुविधिवशिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसिस्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसिस्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसिस्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविधिवशिस्तोत्र सम्पूर्णम्। शत्रुविधिवशिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसिस्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसिस्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसिस्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं। सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविधिवंशी स्तोत्र सम्पूर्णम्। शत्रुविधिवंशिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं। सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसी स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं। सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसी स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन् द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं। सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसी स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं। सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविधिवंशि स्तोत्र सम्पूर्णम्। शत्रुविधिवंशिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं। सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं। सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन द्विषे। इमं सत्त्वे जपे नित्यं विजयशत्रुनाशनं। सहस्रदशकं कुर्यात् कार्यसिद्धि न संशयः। इति श्री शत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्री शत्रुविध्वंसन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा। रक्तशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन्द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविधिवंशि स्तोत्र सम्पूर्णम्। शत्रुविधिवंशिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसिन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन्द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसि स्तोत्र सम्पूर्णम्। शत्रुविध्वंसिनी स्तोत्र। ॐ अस्य श्रीशत्रुविध्वंसिन मन्त्रस्य ज्वलत्यावकृषिः अनुष्टुभ छन्दः अग्निदेवता शत्रुविध्वंसिनी देवता मम शत्रु विध्वंसनार्थ जपे विनियोगः। शत्रुविध्वंसिनी रौद्री त्रिशिरा रक्तलोचनी अग्निज्वाला रौद्रमुखी घोरवृष्टि तपस्विनी दिगम्बरी मुक्तकेशी रक्तयोगी महोदरी। एते स्त्रीकृतघोरे शीघ्रमुच्चाटन्द्विषे इमं सत्त्वे जपे नित्यं विजयशत्रुनाशिनं सहस्रदशकं कुर्यात् कार्यसिद्धिः न संशयः। इति श्रीशत्रुविध्वंसि स्तोत्र सम्पूर्णम्।